ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः सीदसादनम् ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते रुद्राय आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। असाध्यसाधकस्वामिन् असाध्यं तव किं वद। रामदूतकृपां सिन्धो मत्कार्यं साधय प्रभो। अदत्रिपञ्चाशः सर्गः। तस्य तद्वचनं श्रुत्वा दशग्रीवो महाबलः देशकालहितं वाक्यं भ्रातुरुत्तरमब्रवीत्। तस्य तद्वचनं श्रुत्वा दशग्रीवो महाबलः देशकालहितं वाक्यं भ्रातुरुत्तरमब्रवीत्। सम्यगुक्तं हि भवता दूतवद्या विगर्हिता अवश्यन्तु वदादन्यक्रियतामस्य निग्रहः। कपीनां किल लाङ्गूलमिष्टं भवति भूषणं तदस्य दीप्यतां शीघ्रं तेन दग्धेन गच्छतु। ततः पश्यन्त्विमन्दीनमङ्गवैरूप्यकर्षितं समित्तज्ञातयः सर्वे बान्धवाः ससुहृज्जनाः। आज्ञापयद्राक्षसेन्द्रपुरं सर्वं सचत्वरं लाङ्गूलेन प्रदीप्तेन रक्षोभिः परिणीयताम्। तस्य तद्वचनं श्रुत्वा राक्षसाः कोपकर्कशाः वेष्टयन्ति स्म लाङ्गूलं जीर्णैः कार्पासकपट्टिसैः। वेष्टयन्ति स्म लाङ्गूलं जीर्णैः कार्पासकैपटैः। संवेष्ट्यमाने लाङ्गूले व्यवर्धतमहाकपिः शुष्कमिन्धनमासाद्य वनेष्वहुताशनः। तैलेन परिशिच्यादतेऽग्निं तत्रावपातयन् लाङ्गूलेन प्रदीप्तेन राक्षसांस्तानपातयत्। चतुरोषपरितत्मा बालसूर्यसमाननः लाङ्गूलं सम्प्रदीप्तं तु द्रष्टुं तस्य हनूमतः। सहस्रीबालवृद्धाश्च जग्मुप्रीता निशाचराः स भूयः सङ्गतैः क्रूरैराक्षसैर्हरिसत्तमः। निबद्धकृतवान् वीरस्तत्कालसदृशीं मतिं कामं खलु न मे सक्ता निबद्धस्यापि राक्षसाः। चित्वा पाशान् समुत्पत्य हन्यामहमिमान् पुनः यदि भर्तृहितार्थाय चरन्तं भर्तृशासनात्। बध्नन्त्येते दुरात्मानो न तु मे निष्कृतिकृता सर्वेषामेव पर्याप्तो राक्षसानामहं युधि। किन्तु रामस्य प्रीत्यर्थं विशिष्येऽहमीदृशम्। लङ्का चारयितव्या वै पुनरेव भवेदिति रात्रौ न हि सुदृष्टा मे दुर्गकर्मविधानतः। अवश्यमेव द्रष्टव्या मया लङ्का निशाक्षये। कामं बद्धस्य मे भूय पुच्छस्योद्दीपनेन च पीडां कुर्वन्तु रक्षांसि न मेऽस्ति मनसः श्रमः।
ततस्ते संवृताकारं सत्त्ववन्तं महाकपिं परिगृह्य युयुर्हृष्टा राक्षसा कपिकुञ्जरं शङ्खभेरीनिनादैस्तं घोषयन्तः स्वकर्मभिः राक्षसा क्रूरकर्माणश्चारयन्ति स्म तां पुरीम् अन्वीयमानो रक्षोभिर्ययौ सुखमरिन्दिमः हनुमांश्चारयामास राक्षसाणां महापुरीम् अदापश्यद्विमानानि विचित्राणि महाकपिः संवृतान् भूमिभागां स सुविभक्तां च चत्वरान् विदेश्च गृहसम्बाधा कपिशृङ्गाटकानि च तदा रद्योपरद्याश्च तदैव गृहकान्तरान् गृहांशमेघसङ्कासान् ददर्श पवनात्मजः चत्वरेषु चतुष्केषु राजमार्गे तथैव च घोषयन्ति कपिं सर्वे चारीक इति राक्षसाः स्त्रीबालवृद्धा निर्जग्मुस्तत्र कुतूहलात् तं प्रदीपितलाङ्गूलं हनुमन्तं दिदृक्षवः दीप्यमाने ततस्तस्य लाङ्गूलाग्रे हनुमतः राक्षस्यस्ता विरूपाक्ष्यंसुर्देव्यास्तदप्रियं यस्त्वया कृतसंवादः सीते ताम्रमुखः कपिः लाङ्गूलेन प्रदीप्तेन स एष परिणीयते श्रुत्वा तद्वचनं क्रूरमात्मापहरणोपमं वैदेही शोकसन्तप्ता हुताशनमुपागमतु मङ्गलाभिमुखी तस्य सा तदासीन्महाकपेः उपतस्ते विशालाक्षी प्रयता हव्यवाहनं यद्यस्ति पतिशुश्रूषा यद्यस्ति चरितं तपः यदि चास्त्येकपत्नी त्वं सीतो भव हनुमतः यदि किञ्चिदनुक्रोशस्तस्य तस्य मय्यस्ति धीमतः यदि वा भाग्यशेषो मे सीतो भव हनुमतः यदि मां वृत्तसम्पन्नां तत्समागमलालसां स विजानाति धर्मात्मा सीतो भव हनुमतः यदि मां तारयेदार्यः सुग्रीवः सत्यसङ्गरः अस्माद्दुःखामुसंरोधाच्चीतो भव हनुमतः ततस्तीक्ष्णार्चिरव्यग्रः प्रदक्षिणशिखो नलः जज्ज्वालमृगशाभाक्ष्याः शंसन्निव वसिवं कपेः अनुमज्जनकश्चापि पुच्चानलयुतो निलः ववौ स्वास्थ्यकरो देव्याः प्रालेयानिलशीतलः दह्यमाने च लाङ्गूले चिन्तयामास वानरः प्रदीप्तोऽग्निरयं कस्मान्नमान्दहति सर्वतः दृश्यते च महाज्वालः न करोति च मेरुजं शिशिरस्येव सम्पातो लाङ्गूलाग्रे प्रतिष्ठितः अथवा तदिदं व्यक्तं यदृष्टं प्लवता मया रामप्रभावादाश्चर्यं पर्वतः सरितां पतौ यदि तावत् समुद्रस्य मैनाकस्य च धीमतः रामार्धं संभ्रमस्तादृक्किमग्निर्न करिष्यति सीतायाश्चानृशंस्येन तेजसा राघवस्य च पितुश्च मम सख्येन मान्दहति पावकः भूयः स चिन्तयामास मुहूर्तं कपिकुञ्जरः उत्पपातात वेगेन नाद च महाकपिः पुरद्वारं ततः श्रीमान् शैलशृङ्गमिवोन्नतं विभक्तरक्षःसम्भातमाससादानिलात्मजः स भूत्वा शैलसङ्कासः क्षणेन पुनरात्मवान्
ह्रस्वतां परमां प्राप्तो बन्धनान्यवशासयत् विमुक्तश्चाभवत् श्रीमान् पुनः पर्वतसन्निभः वीक्षमाणश्च ददुषे परिगं तोरणाश्रितं सतं गृह्य महाबाहुः कालाय सपरिष्कृतं रक्षिणस्तान् पुनः सर्वान् सोदयामास मारुतिः सतान्निहत्वा रणचण्डविक्रमः समीक्षमाणः पुनरेव लङ्कां प्रदीप्तलाङ्गूलकृताच्चिमाली प्रकाशतादित्य इवाच्चिमाली सतान्निहत्वा रणचण्डविक्रमः समीक्षमाणः पुनरेव लङ्कां प्रदीप्तलाङ्गूलकृताच्चिमाली प्रकाशतादित्य इवाच्चिमाली। इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 53 सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्थाय दुःखक्षयकरो भव। अध 54 सर्गः। वीक्षमाणस्ततो लङ्कां कपिकृतमनोरथः वर्धमानसमुत्साहः कार्यशेषमचिन्तयत्। वीक्षमाणस्ततो लङ्कां कपिकृतमनोरथः वर्धमानसमुत्साहः कार्यशेषमचिन्तयत्। किन्नु कल्ववशिष्टं मे कर्तव्यमिह साम्प्रतं यदेषां रक्षसां भूयः सन्तापजननं भवेत्। वनं तावत् प्रमदितं प्रकृष्टा राक्षसा हताः बलैकदेशः क्षपितः क्षेशं दुर्गविनाशनं। दुर्गे विनाशिते कर्म भवेत् सुखपरिश्रमम् अल्पयत्नेन कार्येऽस्मिन् मम स्यात् सफलश्रमः। यो ह्ययं मम लाङ्गूले दीप्यते हव्यवाहनः अस्य सन्तर्पणं न्यायं कर्तुमेभिर्गृहोत्तमैः। ततः प्रदीप्तलाङ्गूलः सविद्युदिवतो यदः भवनाग्रेषु लङ्काया विचचार महाकपिः। गृहात् गृहं राक्षसाणामुद्यानानि च वानरः वीक्षमाणो ह्यसंत्रस्तः प्रसादां च शशारसः। अवप्लुत्य महावेगप्रहस्तस्य निवेशनम् अग्निं तत्र सनिक्षिप्य श्वसनेन समो बलीं। ततोऽन्यत्पुप्लुवे वेश्म महापार्श्वस्य वीर्यवान्। मुमोच हनुमानग्निं कालानलसिकोपमं वज्रदंसस्य च तदा पुप्लुवे स महाकपिः। सुकस्य च महातेजा सारणस्य च धीमतः तथा चेन्द्रजितो वेश्म ददाह हरियूदपः। जम्बुमाले सुमालेश्च ददाह भवनं ततः रश्मिकेतोश्च भवनं सूर्यशत्रोस्तदैव च ह्रस्वकर्णस्य दंशस्य रोमशस्य च रक्षसः युद्धोन्मत्तस्य मत्तस्य दजग्रीवस्य रक्षसः विद्युज्जिह्वस्य घोरस्य तदा हस्तिमुखस्य च करालस्य पिशाचस्य शोणिताक्षस्य चैव हि कुम्भकर्णस्य भवनं मकराक्षस्य चैव हि यज्ञशत्रोश्च भवनं ब्रह्मशत्रोस्तदैव च नरान्तकस्य कुम्भस्य निकुम्भस्य दुरात्मनः वर्जयित्वा महातेजा विभीषणगृहं प्रति क्रममाणक्रमेणैव ददाह हरिपुङ्गवः। तेषु महार्हेषु भवनेषु महायशः गृहेषु वृद्धिमता वृद्धिं ददाह स महाकपिः। गृहेषु वृद्धिमता वृद्धिं ददाह स महाकपिः। सर्वेषां समतिक्रम्य राक्षसेन्द्रस्य वीर्यवान्
आससादातलक्ष्मीवान् रावणस्य निवेशनं। ततस्तस्मिन् गृहे मुख्ये नानारत्नविभूषिते मेरुमन्दरसङ्कासे सर्वमङ्गलशोभिते प्रदीप्तमग्निमुत्सृज्य लाङ्गूलाग्रे प्रतिष्ठितं। ननाद हनुमान् वीरो युगान्तजलदो यथा श्वसनेन च संयोगादतिवेगो महाबलः। कालाग्निर्वज्ज्वालप्रावर्धत हुतासनः प्रबुद्धमग्निं पवनस्तेषु वेश्मस्वचारयत् अवोच्चस्वनसंयोगादतिवेगो हुतासनः तानि काञ्चन जालानि मुक्तामणिमयानि च भवनान्यवशीर्यन्तरत्नवन्ति महान्ति च तानि भग्नविमानानि निपेतुर्वसुधाचले भवनानीव सिद्धानामम्बरात् पुण्यसंक्षये संजज्ञे तमुलशब्दो राक्षसानां प्रधावताम् स्वगृहस्य परित्राणे भग्नोत्साहोर्जितश्रियां नूनमेषोऽग्निरायातः कपिरूपेण इति क्रन्दत्य सहसा पेतुस्तनन्दयधरा श्रियः क्रन्दन्त्यः सहसा पेतुस्तनन्दयधरा स्त्रियः काश्चिदग्निपरीतेभ्यो हर्म्येभ्यो मुक्तमूर्धजाः पतन्त्यो रेजिरे प्रेद्यः सौदामिन्यविवाम्भरात् वज्रविद्रुमवैडूर्यमुक्ता रजितसंहितान् विचित्रान् भवनान् धातून् स्यन्दमानन्दवर्चसः नाग्निस्तृप्यति काष्ठानां तृणानां हरियूदपः नाग्नेर्नापि विषहस्तानां राक्षसानां वसुन्धरां क्वचित् किंसुकसङ्काशाः क्वचिच्चाल्मलिसन्निभाः क्वचित् कुङ्कुमसङ्काशाः शिखावह्नेश्च काशिरे हनुमता वेगवता वानरेण महात्मना लङ्कापुरं प्रदग्धं तद्रूपेण त्रिपुरं यदा ततस्तु लङ्कापुरपर्यताग्रे समुत्थितो भीमपराक्रमोऽग्निः प्रचार्य चूडावलयं प्रदीप्तो हनुमता वेगवता विसृष्टः युगान्तकालनलतुल्यवेगः समारुतोऽग्निर्ववृद्धे दिवि स्पृको विधूमरश्मिर्भवनेषु सक्तो रक्षशरीराज्यसमर्पितार्चिः आदित्यकोटिसदृशस्सु तेजा लङ्कां समस्तां परिवार्य तिष्ठन् शब्दैरनेकैरशनिप्ररूढैर्विन्दन्निवाण्डं प्रबभौ महाग्निः तत्राम्बरादग्निरतिप्रवृद्धो रोक्षप्रभक्किंसुकपुष्पचूडः निर्वाणधूमाकुलराजयश्च नीलोत्पलाभा प्रचकाशिरेभ्राः वज्रीमहेन्द्रस्त्रिदशेश्वरो वा साक्षाद्यमो वा वरुणो नीला वा रुद्रोऽग्निरर्को दनदश्च सोमो न वानरोऽयं स्वयमेव कालः किं ब्रह्मणः सर्वपितामहस्य सर्वस्य धातुश्चतुराननस्य यः गतो वानररूपधारी रक्षोपसंहारकरप्रकोपः किं वैष्णवं वा कपिरूपमेत्य रक्षो विनाशय परं सुतेजः अनन्तमव्यक्तमचिन्त्यमेकं स्वमायया साम्प्रतमागतं वा इत्येवमाचुर्बहवो विशिष्टा रक्षो गणास्तत्र समेत्य सर्वे सप्राणिसङ्गां सगृहां सवृक्षां दग्धां पुरीं तां सहसा समीक्ष्यां ततस्तु लङ्का सहसा प्रदग्धा स राक्षसा सास्वरदासनागा सपक्षिसङ्गा सवृगसवृक्षां
శృంగా సమృగా సవృక్ష సపక్షి సంగా సమృగా సవృక్ష రురోరదీనా తుములం సశబ్దం ఆతాతః పుత్రకకాంతమిత్రః జీవితం భోగయుతం సుపుణ్యం రక్షోభిరేవం బహుదా బ్రువద్భిः శబ్దకృతో ఘోరతరస్సు భీమः అతాజనజ్వాలసమావృతా స హతప్రవీరా పరివృత్తయోధా హనుమతక్రోధబలాభిభూత బభూవ శాపోపహతేవ లంకా ససంభ్రమత్రస్తవిషన్న రాక్షసాం సమజ్వలజ్వాలహతాససాంకితాం దదర్శ లంకాం హనుమాన్ మహామనాహం స్వయంభుకాపోపహతామివావనిం భంక్త్వా వనం పాదపరత్నసంకులం హత్వా తు రక్షాంసి మహాంతి సంయుగే దగ్ధ్వా పురీం త్వాం గృహరత్నమాలినీం తస్థౌ హనుమాన్ పవనాత్మజః కపిః త్రికూటశృంగాగ్రతలే విచిత్రే ప్రతిష్ఠితో వానరరాజసింహः ప్రదీప్తలాంగూలకృతార్చిమాలి వ్యరాజతాదిత్య ఇవాం సుమాలి స రాక్షసాంస్తాన్ సుబాహుం చ హత్వా వనం చ భంక్త్యా బహుపాదపంతతు విసృజ్య రక్షో భవనేషు చాగ్నిం జగామ రామం మనసా మహాత్మా తతో మహాత్మా హనుమాన్ మనస్వీ నిశాచరాణాం క్షతకృత్కృతార్థః రామస్య నాదస్య జగత్త్రయాణాం శ్రీపాదమూలం మనసా జగామ తతస్తు తం వానరవీరముఖ్యం మహాబలం మారుతతుల్యవేగం మహామతిం వాయుసుతం వరిష్టం ప్రతుష్టువుర్దేవగణాశ్చ సర్వే భంక్త్వా వనం మహాతేజా అత్వా రక్షాంసి సంయుగే దగ్ధ్వా లంకాపురీం రమ్యాం రరాజస మహాకపిః తత్ర దేవాः స గంధర్వాः సిద్ధాశ్చ పరమర్షయः దృష్ట్వా లంకాం ప్రదగ్ధాం తాం విస్మయం పరమం గతాః తం దృష్ట్వా వానరశ్రేష్టం హనుమంతం మహాకపిం కాలాగ్నిరితి సంచింత్య సర్వభూతాని తత్రసుః దేవాశ్చ సర్వే మునిపుంగవాశ్చ గంధర్వవిద్యాధరకిన్నరాశ్చ భూతాని సర్వాణి మహాంతి తత్ర జగ్ముఃపరా ప్రీతిమతుల్యరూపాం దేవాశ్చ సర్వే మునిపుంగవాశ్చ గంధర్వవిద్యాధరకిన్నరాశ్చ భూతాని సర్వాణి మహాంతి తత్ర జగ్ముఃపరాం ప్రీతిమతుల్యరూపాం ఇత్యార్షే శ్రీమద్ రామాయణే వాల్మీకీయే ఆదికావ్యే సుందరకాండే శతపంచాశः సర్గः సమాప్తः. ఆపదామపహర్తారం దాతారం సర్వసంపదాం లోకాభిరామం శ్రీరామం భూయో భూయో నమామ్యహం. త్వమస్మిన్ కార్యనిర్యోగే ప్రమాణం హరిసత్తమాం హనుమన్యత్నమాస్తాయ దుఃఖక్షయకరో భవ. అధ పంచాశः సర్గः. లంకాం సమస్తాం సందీప్య లాంగూలాగ్నిం మహాబలः నిర్వాపయామాస తదా సముద్రే హరిసత్తమः. లంకాం సమస్తాం సందీప్య లాంగూలాగ్నిం మహాబలः నిర్వాపయామాస తదా సముద్రే హరిసత్తమः. సందీప్యమానాం విధ్వస్తాం త్రస్తరక్షో గణాం పురీం అవేక్ష్య హనుమాన్ లంకాం చింతయామాస వానరః. తస్యాభూः సుమహాంస్త్రాసః కుస్సాచాత్మన్యజాయత. లంకా ప్రదహతా కర్మ కిం స్యాత్ కృతమిదం మయా. ధన్యాస్తే పురుషశ్రేష్టా ఏ బుద్ధ్యా కోపముత్థితం నిరుంధంతి మహాత్మానో దీప్తమగ్నిమివాంభసా. క్రుద్ధపాపన్న కుర్యాత్ కః క్రుద్ధో హన్యాద్గురూనపి. క్రుద్ధపరుషయా వాచా నరः సాధూన్ అధిక్షిపేతు.
वाच्यावाच्यं प्रकृपितो न विजानाति कर्षिवचो न विजानाति कर्हिचित् नाकार्यमस्ति क्रुद्धस्य नावाच्यं विद्यते क्वचित् यः समुत्पतितं क्रोधं क्षमयैव निरस्यति यदोरगस्त्वचं जीर्णां स वै पुरुष उच्यते दिगस्तु मां सुदुर्बुद्धिं निर्लज्जं पापकृत्तमम् अचिन्तयित्वा तां सीताम् मग्निदं स्वामि घातुकं यदि दग्धात्वयं लङ्का नूनमार्यापि जानकी दग्धा तेन मया भर्तुर्हन्तं कार्यमजानत यदद्दमययारम्भस्तत्कार्यमवसादितं मया हि दहता लङ्कां न सीता परिरक्षिता ईषत्कार्यमिदं कार्यं कृतमासीन्न संशयः तस्य क्रोधाभिभूतेन मया मूलक्षयः कृतः विनष्टा जानकी नूनं न ह्यदग्धप्रदृश्यते लङ्कायां कश्चिदुद्देशः सर्वा भस्मीकृता पुरी यदि तद्विहतं कार्यं मम प्रज्ञा विपर्ययात् इहैव प्राणसन्न्यासो ममापि ह्यद्य रोचते किमग्नौ निपतां यद्य आहोस्विद्बडवामुखे शरीरमाहो सत्त्वानां दद्मिसागरवासिनां कथं हि जीवता शक्यो मया द्रष्टुं हरीश्वरः तौ वा पुरुषशार्दूलौ कार्यसर्वस्वघातिनां मया खलु तदेवेदं रोषदोषात् प्रदर्शितं प्रदितं त्रिषु लोकेषु कपित्वमनवस्थितं दिगस्तु राजसंभावमनीशमनवस्थितम् ईश्वरेणापि यद्रागान्मया सीता न रक्षिता विनष्टायां तु सीतायां तावुभौ विनशिष्यतः तयोर्विनाशे सुग्रीवः सबन्धुर्विनशिष्यति एतदेव वच श्रुत्वा भरतो भातृवत्सलः धर्मात्मा सह शत्रुघ्नः कथं शक्ष्यति जीवितुं इक्ष्वाकुवंशे धर्मिष्ठे गते नाशमसंशयं भविष्यन्ति प्रजाः सर्वाः शोकसन्तापपीडिताः तदहं भाग्यरहितो लुप्तधर्मार्धसङ्ग्रहः रोषदोषपरीतात्मा व्यक्तं लोकविनाशनः इति चिन्तयतस्तस्य निमित्तान्युपपेदिरे पूर्वमप्युपलब्धानि साक्षात् पुनरचिन्तयतु अथवा चारु सर्वाङ्गी रक्षिता स्वेन तेजसा न नशिष्यति कल्याणी नाग्निरग्नौ प्रवर्तते न हि धर्मात्मनस्तस्य भार्याममिततेजसः स्वचारित्राभिगुप्तां तां स्प्रष्टुमर्हति पावकः नूनं रामप्रभावेन वैदेह्या सुकृतेन च यन्मां दहनकर्मायं नानाहद्दव्यवाहनः त्रयाणां भरतादीनां भातॄणां देवता च रामस्य च मनःकान्ता सा कथं विनशिष्यति यद्वा दहनकर्मायं सर्वत्र प्रभुरव्ययः न मे दहति लाङ्गूलं कथमार्यां प्रदक्ष्यति पुनश्च चिन्तयत्तत्र हनुमान् विस्मितस्तदा हिरण्यनावस्य गिरेर्जलमध्ये प्रदर्शनं तपसा सत्यवाक्येन अनन्यत्वाच्च भर्तरीम् अपि सा निर्दहेदग्निं न तामग्निप्रदक्ष्यति सतदा चिन्तयंस्तत्र देव्या धर्मपरिग्रहं शुश्राव हनुमान् वाक्यं चारणानां महात्मनाम् अहो खलु कृतं कर्म दुष्करं हि हनुमताम् अग्निं विसृजतावेक्ष्णं भीमं राक्षससद्मनीं प्रपलायितरक्षस्त्री बालवृद्धसमाकुलां जनकोलाहलाद्माता क्रन्दन्तीवाद्रिकन्दरे दग्धेयं नगरी सर्वा साट्टप्राकारतोरणां जानकी न च दग्धेति विस्मयोद्भुत एव नः
सनिमित्तैश्च दुष्टार्दैः कारणैश्च महागुणैः ऋषिवाक्यैश्च हनुमानभवत्प्रीतमानसः ततः कपिप्राप्तमनोरथास्तमक्षतां राजसुतां विदित्वा प्रत्यक्षतस्तां पुनरेव दृष्ट्वा प्रतिप्रयाणाय मतिं चकार ततः कपिप्राप्तमनोरथास्तमक्षतां राजसुतां विदित्वा प्रत्यक्षतस्तां पुनरेव दृष्ट्वा प्रतिप्रयाणाय मतिं चकार। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे पञ्चपञ्चाशः सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमां हनुमन्यत्नमास्थाय दुःखक्षयकरो भवाम्। अदशत्पञ्चाशः सर्गः। ततस्तु शिंशुपामूले जानकीं पर्यवस्थिताम् अभिवाद्याब्रवीद्दिष्ट्या पश्यामि त्वामिहाक्षताम्। ततस्तु शिंशुपामूले जानकीं पर्यवस्थिताम् अभिवाद्याब्रवीद्दिष्ट्या पश्यामि त्वामिहाक्षताम्। ततस्तु शिंशुपामूले जानकीं पर्यवस्थिताम् ततस्तु शिंशुपामूले जानकीं पर्यवस्थिताम् अभिवाद्याब्रवीद्दिष्ट्या पश्यामि त्वामिहाक्षताम्। ततस्तं प्रस्थितं सीता वीक्षमाणा पुनः पुनः भर्तृस्नेहान्वितं वाक्यं हनुमन्तमभाषत काममस्य त्वमेवैकः काममस्य त्वमेवैकः कार्यस्य परिसाधने पर्याप्तः परवीरग्नयशस्यस्ते बलोदयः शरैः सुसङ्कुलां कृत्वा लङ्कां परबलार्दनः मान्नयेद्यति काकुत्सः तत्तस्य सदृशं भवेत् तद्यदा तस्य विक्रान्तमनुरूपं महात्मनः भवेदाहवसूरस्य तदात्ममुपपादय तदद्धोपहितं वाक्यं प्रसृतं हेतुसंहितं निशम्य हनुमां तस्या वाक्यमुत्तरमब्रवीत् क्षिप्रमेष्यति काकुत्स्थो हर्युक्षप्रवरैर्वृतः यस्ते युधि विजित्यारीन् शोकं व्यपनयिष्यति एवमाश्वास्य वैदेहीं हनुमान् मारुतात्मजः गमनाय मतिं कृत्वा वैदेहीमभ्यवादयतु ततः स कपिशार्दूलः स्वामी सन्दर्शनोत्सुकः आरुरोह गिरिश्रेष्ठमरिष्टमरिमर्दनः तुङ्गपद्मकजुष्टाभिर्जीलाभिर्वनराजिभिः सोत्तरीयमिवाम्बोधैः शृङ्गान्तरविलम्बिभिः बोध्यमानमिव प्रीत्या दिवाकरकरैः शुभैः उन्मिषन्तमिवोद्धूतैर्लोचनैरिव धातुभिः तोयौगणिस्वनैर्मन्द्रैः प्रादीतमिव सर्वतः प्रगीतमिव स्पष्टैर्नानापश्रवणस्वनैः देवदारुभिरुत्युच्चैर्दूर्ध्वबाहुमिव स्थितं प्रपातजलनिर्घोषैः प्राकृष्टमिव सर्वतः वेपमानविवस्यामैः कम्पमानैः शरद्गणैः वेणुभिर्मारुतोद्धूतैः कूयन्तमिव कीचकैः निःश्वसन्तमिवामर्षाद् घोरैराशिविषोत्तमैः निहारकृतगम्भीरैर्ध्यायन्तमिव गर्भरैः मेघपादनिभैपादैः प्रक्रान्तमिव सर्वतः जृम्भमाणमिवाकाशे शिखरैरभ्रमादिभिः कूटैश्च बहुधा कीर्णैः शोभितं बहुकन्दरैः सालतारास्वकर्णैश्च वंशैश्च बहुभिर्वृतं लतावितानैर्विततैः पुष्पवद्भिरलङ्कृतं नानामृगगणाकीर्णं धातुनिष्यन्दभूषितं
बहुप्रस्रवणोपेतं शिलासञ्चयसङ्कटं महर्षियक्षगन्धर्वकिन्नरोरगसेवितं लतापादपसंवादं सिंहाद्युषितकन्दरं व्याघ्रसङ्गसमाकीर्णं स्वादुमूलफलोदकं तमारुरोह हनुमान् पर्वतं पवनात्मजः रामदर्शनशीघ्रेण प्रहर्षेणाभिचोदितः तेन पादतलाक्रान्ता रम्येषु गिरिशानुषु सुघोषाः समशीर्यन्तशिलाचूर्णीकृतास्ततः स तमारुह्य शैलेन्द्रं व्यवर्धत महाकपिः दक्षिणादुत्तरं पारं प्रार्थयन् लवणाम्बसः आदिरुह्य ततो वीरः पर्वतं पवनात्मजः ददर्श सागरं भीमं मीनोरगनिवेनिषेवितं समारुतैवाकाशं मारुतस्यात्मसम्भवः प्रपेदे हरिशार्दूलो दक्षिणादुत्तरां दिशं सतता पीडतस्तेन कपिना पर्वतोत्तमः रराससहसैर्भूतैः प्रविशन् वसुधातलं कम्पमानैश्च शिखरैः पदद्भिरपि चद्रुमैः तस्योरुवेगोन्मदिताः पादपा पुष्पशालिनः निपेतुर्भूतले रुग्धाः शक्रायुधहता इव कन्दरोदरसंस्थानां पीडितानां महौजसां सिंहानां निनदो भीमो नभो विन्दन्न शुश्रुवे स्रस्तव्या विद्धवसना व्याकुलीकृतभूषणाः विद्याधर्म्यः समुत्पेतुः सहसा धरणीधरात् अतिप्रमाणो बलिनो दीप्तजिह्वा महाविशाः निपीडितशिरोग्रीवा व्यवेष्टन्तमहाहयः किन्नरोरगन्धर्वयक्षविद्याधरास्तदा पीडितं तन्नगवरं त्यक्त्वा गगनमास्थिताः स च भूमिधरः श्रीमान् बलिना तेन पीडितः सवृक्षशकरोदग्रः प्रविवेशरसातलं 10 योजनविस्तारस्त्रिंशद्योजनमुच्चितः धरण्यां समतां यातः स बभूव धराधरः सलिलङ्गयुषुर्भीमं सलीलं लवलार्णवं कल्लोलास्पालवेलान्तमुत्पपातनभो हरिः धरण्यां समतां यातः स बभूव धराधरः सलिलिङ्गयुषुर्भीमं सलीलं लवलार्णवं कल्लोलास्पालवेलान्तमुत्पपातनभो हरिः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 56 सर्गः समाप्तः। आपदामहत्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् हनुमन्यत्नमास्थाय दुःखक्षयकरो भवाम्। अध 57 सर्गः। सचन्द्रकुमुदं रम्यं सार्ककारण्डवं शुभं तिस्यश्रवणकादम्बमभ्रशैवालचाद्वलं सचन्द्रकुमुदं रम्यं सार्ककारण्डवं शुभं तिस्यश्रवणकादम्बमभ्रशैवालचाद्वलं पुनर्वसुमहामीनं लोहिताङ्गमहाग्रहम् ऐरावतमहाद्वीपं स्वातिहंसविलोलितं वातसङ्गातजातोर्मिचन्द्रांशु शिशिराम्भुमत् भुजङ्गयक्षगन्धर्वप्रबुद्धकमलोत्पलं हनुमान् मारुतगतिर्महानौरिव सागरम् अपारमपरिश्रान्तः पुप्लुवे गगनार्णवं ग्रसमान इवाकाशां तारादिपमिवोल्लिखन् अरण्यवसनक्षत्रं गगनं सार्कमण्डलं मारुतस्यात्मजः श्रीमान् कपिर्व्योमचरो महान् हनुमान् मेघजालानि विकर्षन्निव गच्छति पाण्डरारुणवर्णानि नीलमाञ्जिष्टकानि च हरितारुणवर्णानि महाभ्राणि चकाशिरे प्रविशन्नभ्रजालानि निष्क्रामंस्य पुनः पुनः
प्रच्छन्नश्च प्रकाशश्च चन्द्रमा इव लक्ष्यते विदाभ्रगणापन्नगोचरो धवलाम्बरः दृश्यादृश्यतनुर्वीरस्तदा चन्द्रायतेऽम्बरे तार्क्ष्यायमानो गगने बभासे वायुनन्दनः धारयन्मेघवृन्दान्निष्पतंश्च पुनः पुनः निष्पतञ्च पुनः पुनः नदन्नादेन महता मेघस्वनमहास्वनः प्रवरान् राक्षसान् हत्वा नानुविस्राव्य चात्मनः आकुलां नगरीं कृत्वा व्यदयित्वा च रावणम् अर्दयित्वा बलं घोरं वैदेहीमभिवाद्य च आजगममहातेजाः पुनर्मध्येन सागरं पर्वतेन्द्रं सुनाभं च समुपस्पृश्य वीर्यवान् जामुक्त इव नाराचो महावेगोऽभ्युपागतः न किञ्चिदनुसम्प्राप्तः समालोक्य महागिरिं महेन्द्रं मेघसङ्काशं ननाद हरिपुङ्गवः सपूरयामास कपिर्दिशो दशसमन्ततः नदन्नादेन महता मेघस्वनमहास्वनः सतन्देशमनुप्राप्तः सुहृद्दर्शनलालसः ननाद हरिशार्दूलो लाङ्गूलं चाप्यकम्पयत् तस्य नानद्यमानस्य सुपर्णचरिते पथि फलतीवास्य घोषेण गगनं सर्गमण्डलं ये तु तत्रोत्तरे तीरे समुद्रस्य महाबलाः पूर्वं संविष्टिताः शूरा वायुपुत्रदिदुक्षवः महतो वायुनुन्नस्य तो यदस्येव गर्जितं शुश्रुवस्ते तदा घोषमारुवेगं हनूमतः ते दीनवदनाः सर्वे शुश्रुवकाननौकसः वानरेन्द्रस्य निर्घोषं पर्जन्यनिनदोपमं निशम्य नदतो नादं वानरास्ते समन्ततः बभूवुरुत्सुकाः सर्वे सुहृद्दर्शनकाङ्क्षिणः जाम्बवांस्तु हरिश्रेष्ठप्रीतिसंवृष्टमानसः उपामन्त्रहरीन् सर्वानिदं वचनमब्रवीत् सर्वदा कृतकार्योऽसौ हनुमान्नात्र संशयः न ह्यस्याकृतकार्यस्य नादं एव विदो भवेत् तस्य बाहुरुवेगञ्च निनादञ्च महात्मनः निशम्य हरयो हृष्टाः समुत्पेतुस्ततस्ततः तेन गाग्रान्नगाग्राणि शिखराच्चिखराणि च प्रहृष्टाः समपद्यन्त हनुमन्तं दिदृक्षवः ते प्रीता पादपाग्रेषु गृह्य शाखासु पुष्पिताः वासांसीव प्रशाखाश्च समाविद्यन्त वानराः गिरिगह्वरसंलीनो यदा गर्जति मारुतः एवं जगर्ज बलवान् हनुमान् मारुतात्मजः तमब्रगणसङ्काशमापतन्तं महाकपिं दृष्ट्वा ते वानराः सर्वे तस्तु प्राञ्जलयस्तदा ततस्तु वेगांस्तस्य गिरेर्गिरिनिभः कपिः निपपात महेन्द्रस्य शिखरे पादपाकुले हर्षेणापूर्वमानोऽसौ रम्ये पर्वतनिर्झरे छिन्नपक्ष इवाकाशात् पपात धरणीधरः ततस्ते प्रीतमनसः सर्वे वानरपुङ्गवाः हनुमन्तं महात्मानं परिवार्योपतस्थिरे परिवार्य च ते सर्वे परां प्रीतिमुपागताः प्रहृष्टवदनाः सर्वे तमरोगमुपागतम् उपायनानि चादाय मूलानि च फलानि च प्रत्यच्चयन् हरिश्रेष्ठं हरयो मारुतात्मजम् हनूमां सुगुरून् वृद्धान् जाम्बवत्प्रमुखांस्तदा कुमारमङ्गलं चैव सोवन्दत महाकपिः सताभ्यां पूजितः पूज्यः कविभिश्च प्रसादितः दृष्टा सीतेति विक्रान्तः संक्षेपेण न्यवेदयत् निससाद च हस्तेन गृहीत्वा वालिनः सुतं रमणीयवनोद्देशे महेन्द्रस्य गिरेस्तदा हनुमानब्रवीदृष्टत्तदा तान् वानरर्षभान् अशोकवनिका संस्था दृष्टा सा जनकात्मजा
रक्ष्यमाणा सुघोराभिराक्षसीभिरनिन्दिता एकवेणीधरा दीना रामदर्शनलालसा उपवासपरिश्रान्ता जटिला मलिना कृशा ततो दुष्टेति वचनं महार्दममृतोपमं निशम्य मारुते सर्वे मुदिता वानराभवन् क्ष्वेलन्त्यन्ये नदन्त्यन्ये गर्जन्त्यन्ये महाबलाः चक्रुक्किलिकिला मन्ये प्रतिगर्जन्ति चापरे केचिदुच्चित्रलाङ्गूलाः प्रहृष्टा कपिरां केचिदुच्चित्रलाङ्गूलाः प्रहृष्टा कपिकुञ्जराः अञ्चिता यतदीर्घानि लाङ्गूलानि प्रविव्यदुः अपरे च हनुमन्तं वानरोपमम् आप्लुत्य गुरुशृङ्गेभ्यः संस्पृशन्ति स्म हर्षिताः उक्तवाक्यं हनुमन्तमङ्गदस्तमदाब्रवीत् सर्वेषां हरिवीराणां मध्ये वचनमुत्तमं सत्त्वे वीर्येण ते कश्चित् समो वानर विद्यते यदवप्लुत्य विस्तीर्णं सागरं पुनरागतः अहो स्वामिनि ते भक्तिरहो वीर्यमहो धृतिः दृष्ट्या दृष्टा त्वया देवी रामपत्नी यशस्विनी दृष्ट्या त्यक्षति काकुत्सः शोकं सीतावियोगजम् ततोऽङ्गदं हनुमन्तं जाम्बवन्तं च वानराः परिवार्य प्रमुदिता भेजिरे विपुलाः शिलाः श्रोतुकामाः समुद्रस्य लङ्घनं वानरोत्तमाः दर्शनं चापि लङ्कायाः सीताया रावणस्य च तस्तु प्राञ्जलयः सर्वे हनुमद्वदनोन्मुखाः तस्थौ तत्राङ्गदः श्रीमान् वानरैर्बहुभिर्वृतः उपास्यमानो विबुधैर्दिवि देवपतिर्यथा हनुमता कीर्तिमता यशस्विना तदाङ्गदेनाङ्गदबद्धबाहुनां मुदा तदाध्यासितमुन्नतं महन् महीधराग्रं ज्वलितं श्रिया भवतु हनुमता कीर्तिमता यशस्विना तदाङ्गदेनाङ्गदबद्धबाहुनां मुदा तदाध्यासितमुन्नतं महन् महीधराग्रं ज्वलितं श्रियाभवत्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 57 सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमां हनुमन्यत्नमास्थाय दुःखक्षयकरो भव। यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तमः। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यः सकलं परस्मै नारायणायेति समर्पयामि। श्रीमन्नारायणायेति समर्पयामि। सर्वं श्रीकृष्णार्पणमस्तु। श्रीरघुनन्दनपरब्रह्मणे नमः। ॐ शान्तिः शान्तिः शान्तिः।